अस्य श्री हनुमत्कवच स्तोत्र महामन्त्रस्य श्रीरामचन्द्र ऋषिः वीर हनुमान् देवता अनुष्टुप् छन्दः श्रीरामदूत श्री आञ्जनेय प्रीत्यर्थे स्तोत्र जपे विनियोगः। ओम हनुमानञ्जनासूनुर्वायुपुत्रो महाबलः रामेष्टः फल्गुणसखः पिङ्गाक्षो मितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठेन्नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। स्फाटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वय संशोभिमुखाम्भोजं हरिं भजेत् आञ्जनेयमतिपाटलाननं काञ्चनाद्